नमः सर्वेभ्यः। अद्य भवतां सर्वेषाम् अस्माकं विवक्षुसम्मेलने संलापशालायां हार्दं स्वागतम् अस्ति, अभिनन्दनं च अस्ति। अस्माकं विषयः बहु विशेषः अस्ति, अपि च चलति एव। नवरात्रौ उपरि अस्माकं यः पि एफ् बोधनमस्ति अत्र सम्यक् रूपेण चलति। जनाः आगत्य बहु सम्यक् रूपेण, यथा प्रथमं दिवसे माता शैलपुत्री उपरि अभवत्, अपि च द्वितीयदिवसे माता ब्रह्मचारिणी तस्याः उपरि बहु सम्यक् रूपेण अत्र वार्ता अभवत्। अद्य तृतीयदिवसे अपि बहु विशेषरूपेण वयं वार्तां करिष्यामः। सर्वप्रथमम् अहं ध्येयमन्त्रेण सह अस्माकं सम्मेलनः प्रारम्भं करिष्यामि। आम्, अमितजी, भवान् ध्येयमन्त्रं वक्तुमिच्छति वा? आमां, स्वागतम् अस्ति, कृपया। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा धयामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददामयम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मीयमानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। जयतु संस्कृतं जयतु भारतम्। जयतु संस्कृतं जयतु भारतं। भवन्तः एकवारं मनसि चिन्तयन्तु यत् संस्कृते एव वयं संस्कृत्याः वार्तां करिष्यामः, कियत् सुन्दरी वार्ता अस्ति। एवं भविष्यति। तर्हि अद्य चैत्रमासे शुक्लपक्षस्य तृतीया तिथिः अद्य अस्ति। अपि च अद्य दिवसे वयं मातुः चन्द्रघण्टायाः भजनं, कीर्तनं, वन्दनां करिष्यामः। अपि च बहु सम्यक् रूपेण वयं यापि कथा वर्तते तस्य विषये अपि वार्तां करिष्यामः। तो सर्वप्रथमं तु एतदेव अस्ति, यदि भवन्तः चित्रं दृष्टवन्तः तर्हि मातुः चन्द्रघण्टायाः चित्रे किम् अस्ति, तस्य 10 हस्ताः वयं द्रष्टुं शक्नुमः। अपि च प्रत्येकस्मिन् हस्ते अनेकाः शस्त्राः वर्तन्ते, तत्र अस्त्र वर्तन्ते तत्र। अपि च यदि अहम् उक्तमासं ह्यः परह्यः यत् यदि वयं मातुः यः 9 दिवसाः सन्ति तर्हि एकां यात्राम् एव अस्ति। कथं बालकालतः वृद्धकालपर्यन्तं कथं यात्रा अस्ति, तर्हि वार्ता गच्छति स्म यत् ह्यः माता ब्रह्मचारिणी अभवत्। यतोहि ज्ञानार्जनं यस्मिन् आश्रमे वयं वार्तां कृतवन्तः, ब्रह्मचर्य आश्रमे, तो तत्र ज्ञानार्जनं भवति स्म। अग्रे यदि ब्रह्मचरिणी अग्रे वयं गमिष्यामः तर्हि माता बहु कुशलरूपेण अनेकेषु कलासु बहु निपुणा भवति, और तस्मात् कारणात् सा अस्त्रशस्त्रस्य विषये पारङ्गता अस्ति, शास्त्रे पारङ्गता अस्ति सा। एवं वार्ता भवति। तर्हि अहम् एतत् उक्त्वा आह्वयामि। कोऽपि वक्तुमिच्छति वा अद्य सर्वप्रथमम्? आम् अमितजी, कृपया आगत्य स्वविचारान् अत्र प्रेषयतु। स्वागतमस्ति। सर्वप्रथमं नमो नमः सर्वेभ्यः। अद्य अहं माता चन्द्रघण्टा उपरि वार्तां करिष्यामः। तो अहं केवलं माता चन्द्रघण्टा उत्पत्ति उपरि
वार्ता कुर्मः अहं। तो माता वो चंद्रघंटा उत्पत्ति मध्ये द्वयं कथा प्रचलितः अस्ति। तो एक कथा अनुसारं यदा देवी शक्ति यज्ञे अग्नौ स्वसरिषा दग्धवती तदा सा हिमालयस्य पर्वतराजस्य गृहे गृहे पार्वतीरूपेण पुनर्जन्मम् अवाप्तवती। पार्वती शिवस्य विवाहः कर्तुम् इच्छति स्म, यस्य कृते सा घोर तपस्या कृतवती। तयोः विवाहदिने यदा भगवान् शिव सर्वैः अघोरिभिः सह पार्वतीं स्वेन च नेतुम् आगतः, तदा शिवस्य एतत् रूपं दृष्ट्वा तस्य माता पितरौ अतिथयः च भयभीताः अभवन्। तथा च पार्वत्याः माता मौना देवी भयात् प्रायः मूर्छिता अभवत्। एतत् सर्वं दृष्ट्वा पार्वती देवी चन्द्रघण्टारूपं स्वीकृत्य शिवस्य समीपं गत्वा स अतीव विनयेन शिवं सुन्दरराजकुमाररूपेण प्रकीर्तुं पृष्टवान्। शिव अपि तद् अनुमोदितवान्। पार्वती तदा परिवारस्य कार्यभारं स्वीकृत्य सर्वाणि अप्रिये स्मृत्य लेटित्वा विवाहं कृतवन्तौ। एतस्य प्रथम कथा अस्ति। द्वितीय कथा अनुसारं माँ दुर्गा प्रथम रूपं माँ शैलपुत्री अस्ति। द्वितीयं माँ ब्रह्मचारिणी रूपे अस्ति, जो भगवान शंकर शंकरस्य पत्याः रूपे इच्छति इति मन्यते। यदा माता ब्रह्मचारिणी भगवन्तः शंकर पतिं लभते तदा सा आदिशक्तिरूपेण प्रादुर्भूत्वा चंद्रघंटा भवति। दुर्गा माता चंद्रघंटस्य अवतारं गृहीतवती आसीत् यदा जगति रक्षाणाम् आतङ्कः वर्धयितुम् आरब्धः अस्ति। तस्मिन् समये अपि महिषासुरस्य देवानां च मध्ये घोरयुद्धं प्रचलति स्म। महिषासुरः देवराज इन्द्रस्य सिंहासनं प्राप्तुम् इच्छति स्म। स्वर्गलोकस्य शासनस्य इच्छाया पूर्त्यर्थे एतत् युद्धं कुर्वन् आसीत्। यदा देवा महिषासुरस्य इच्छानां ज्ञातवन्तः तदा ते व्यथिता भूत्वा भगवतः ब्रह्मा विष्णु महेशस्य पुरतः आगतवन्तः। ब्रह्मा विष्णु महेश च देवानां वचनं श्रुत्वा क्रोधं प्रकटितवन्तः। त्रयाणां मुखात् क्रुधौ यत् ऊर्जा निर्गच्छति स्म तत् च तेन ऊर्जया अवतारिता देवी शंकरशूलं, विष्णुचक्रम्, इंद्रघंटां, सूर्यं, महिमा, खड्गं, सिंह च तस्मै देवीम् अयच्छत। तदनन्तरं माता चंद्रघंटा महिषासुरं हत्वा देवानां रक्षणं कृत्वा इति माता चंद्रघंटा उत्पत्ति कथा अस्ति। धन्यवादः। बहु बहु सम्यक् अमितजी, बहु सम्यक् भवान् उक्तवान्। शिवविवाहस्य विषये या कथा अस्ति एतस्मिन् विषये तो मम अपि नूतनम् अवबोधनम् अभवत्। अपि च एतत् कथा तो बहु प्रसिद्धा अस्ति। यथा महिषासुरवधाये माता चन्द्रघण्टायाः जन्मम् अभवत्। यतोहि ये देवताः आसन् ते ब्रह्मा विष्णुमहेश पार्श्वे गतवन्तः, अपि च प्रार्थनामपि कृतवन्तः। तत्पश्चात् कथा अस्ति कि ते जनाः कुपिताः जाताः और तस्मात् कारणात् तेषां मुखात् अग्निः प्रज्वलिता भवति स्म। अपि च तस्य अग्नितः एव मातुः चन्द्रघण्टायाः जन्म अभवत्। और यथा भवान् उक्तवान् कि सर्वे जनाः स्व अस्त्रशस्त्राः तत्र प्रदानं कृतवन्तः, अपि च इन्द्रघण्टा दत्तवान्, एवमपि अस्ति। और भगवान् सूर्यः तलवार दत्तवान्, अपि च तस्य सवारी यः अस्ति सिंहः, एतत् सः प्रदत्तः। और एवं तो सर्वे अहं यथा उक्तवान् कि
10 हस्ताः सन्ति मातुः। तो बहु सम्यक् रूपेण भवान् स्व अवबोधनम् अत्र प्रस्तुतं कृतवान्। नमः सिंहासनेश्वर्यै। तर्हि अग्रे चलामः। सङ्गीता महोदया अस्ति अस्माभिः सह। कृपया स्व अवबोधनं कृपया प्रेषयतु। नमो नमो नमः। अद्य चैत्रनवरात्र्याः तृतीयदिवसे चन्द्रघण्टादेव्याः पूजयामः। दुर्गामाता राक्षसाणां वधाय शस्त्रास्त्राणि सम्पत्य सिंहम् आरूढ्य प्रकटवती। एतस्यां रूप्यां मातरि मस्तके घण्टायाः आकारयाः अर्धचन्द्रं धारयति। अतः मातुः नाम चन्द्रघण्टा अवेहि। चन्द्रघण्टा मातरं पूजनं कृत्वा भक्ताः पराक्रमता निर्भयता च लभन्ते। किञ्चित् चिन्तयेम, केवलं पूजनं कृत्वा सिद्धिं प्राप्नुमः किम्? निश्चयेन विना पुरुषार्थेन किमपि न उपलभ्यते। दुर्गा माता तस्याः विविधरूपयाः प्रकटीकृत्वा अस्माकं पुरुषार्थाय आदर्शं मार्गदर्शनं च करोति। तस्यां 10 भुजासु नाना अस्त्रशस्त्रासु तस्याः क्षमत्वं दर्शयति। बहुकार्यक्षमत्वम् इत्युक्ते मल्टीटास्किंग कैपेबिलिटी। सर्वकालेषु चन्द्रसदृशं शीतलमनसा सर्वकार्येषु सिद्धयति इति। That's all. कृपया कथयतु, यथा रूप देवी रूप विशेषण अस्ति का? रूपयाः शुद्धम अशुद्धम, आकार आकारयाः और आकारस्य। अंडरस्टूड? वो रूप इज स्त्रीलिंग पुल्लिंग और मतलब विशेषण के हिसाब से चेंज होगा। यदि वयं वदिष्यामः मातृरूपं, तो मातृरूपं भविष्यति। तत्तु नपुंसक समास भूत्वा नपुंसकलिङ्ग मध्ये एव आगमिष्यति मातृरूपं। किन्तु यदि वयं वदिष्यामः कि मातृआभाय, यतोहि यदि वयं स्त्रीलिङ्ग प्रयोगं करिष्यामः मातृसन्दर्भे, तर्हि तु स्त्रीलिङ्ग भविष्यति। किन्तु रूपम् एक नपुंसकलिङ्ग शब्द अस्ति, अतः रूपस्य भविष्यति। तो अब ये गलत बोला मैंने। मैं फिर से बता देती, मैं पूछ देती हूँ। एतस्यां रूप्यां मातरि मस्तके घंटायाः आकारयाः अर्धचन्द्रं धारयति। अब ये करेक्ट है कि नहीं? न भगिनी, अत्र करणीयम् एतस्मिन् रूपे रूपे होगा। अच्छा, नपुंसक ही होगा। हाँ। अच्छा। हाँ, ये मुझे जरा समझ में नहीं आ रहा था कि वो सेम वे आकार ऑल्सो इज, आकार भी आकारे। अकारः पुल्लिङ्गः शब्दः अस्ति, अकारे भविष्यति। अकारे। अच्छा, तो ये गलत बोला। ये मुझे समझ में नहीं आया था कि विशेषण होएगा या चेंज होगा। बस इतना ही आता है। धन्यवाद। बहु धन्यवादः संगीता महोदया, धन्यवादः आदर्शाय। बहु सम्यक् उद्बोधनं भवती अत्र कृतवती, यत् केवलं पूजां कृत्वा एव सर्वं नागमिष्यति। पुरुषार्थः अपि बहु तस्य महत्त्वम् अस्ति। तर्हि भवती बहु सम्यक् रूपेण उक्तवती, एतत् मन्यामहे। तर्हि
अग्रे अग्रे अपि चलामः। बालाजी कृपया आगच्छतु, स्वविचारान् अत्र प्रेषयतु अस्माभिः सह। नमो नमः। मम नाम बालसुब्रह्मण्यः। आयोजकानाम् उपकर्मस्य अहं प्रशंसां करोमि। तस्य सफलतायै मम शुभकामना। मम एकः अनुरोधः अस्ति। कृपया मम सर्वाः दोषाः अवलोकयन्तु, संशोधनं करोतु। प्रतिवर्षं 4 नवरात्राणि भवन्ति, परन्तु केवलं 2 एव बहुधा आचर्यन्ते। चैत्रनवरात्रः, शरदनवरात्रः च। गुप्तनवरात्रः द्वयम् अस्ति, माघः आषाढः च। अद्य चैत्रनवरात्रस्य तृतीयदिवसः अस्ति। अद्य माता चन्द्रघण्टां पूज्यते। सा भगवन्तं विवाहितवती। तदनन्तरं सा ललाटे अर्धचन्द्रं धारयति स्म। अतः सा चन्द्रघण्टा उच्यते। सा व्याघ्रम् आरोहयति। तस्याः 10 हस्ताः सन्ति। तस्याः 8 हस्तेषु कमलः, धेनुः, बाणः, गदा, जपमाला, कमण्डलुः, त्रिशूलं, खड्गः च अस्ति। तस्याः 5 दक्षिणहस्तात् अभयमुद्रायाम् अस्ति। 5 वामहस्तः वरदमुद्राया अस्ति। सा श्वेतपुष्पमालां धारयति। तस्याः शिरसि रत्नखचितमुकुटम् अस्ति। पीतपुष्पपञ्चामृतं मिश्री च अर्पणं कर्तव्यम्। भोगः क्षीरयुक्तः भवेत्। तस्याः पूजार्थं मन्त्रम् अस्ति। पिण्डज प्रवरारूढा चन्दकोपास्त्रकैर्युक्ता। प्रसादं तनुते मह्यं चन्द्रघटेति विश्रुता। तस्याः महामन्त्रम् अस्ति। या देवी सर्वभूतेषु मां चन्द्रघण्टां रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। तस्याः बीजमन्त्रम् अस्ति। ऐं श्रीं शक्त्यै नमः। भक्तः तां पूजयित्वा मानसिकं शान्तिं प्राप्नोति। तस्याः आराधनेन परमशक्तिम् अनुभवति। धन्यवादः। बहवः धन्यवादाः महोदय। भवान् तो सर्वमेव बहु संक्षिप्तरूपेण सर्वम् उक्तवान्। सर्वं यः अपि धन्यवादः। भवत्याः कर्मेण कल्पना whatever. Okay, your initiative excellent. धन्यवादः। धन्यवादः महोदय। भवान् सत्यम् उक्तवान् यत् मातुः यः अपि भजति सः बहु पराक्रमी अपि च निर्भयः भविष्यति एव, यतोहि सा अभये मुद्रां स्थिता अस्ति। अपि च चित्रं दृष्ट्वा किञ्चित् एवम् अपि मनसि मम आगच्छति यत् सा युद्धस्य कृते सज्जा अस्ति। अपि च सर्वं बहु सम्यक् रूपेण सा ज्ञानं प्राप्तवती, अपि च निपुणा अपि अस्ति सा विविधेषु कलासु। तो एवं सर्वम् अस्ति तत्र। अपि च अत्र
यथा भवान् सम्यक् हस्तेषु किं किम् अस्ति तत्र बहु सम्यक् रूपेण उक्तवान् और एतदपि अस्ति यत् आत्मिक उन्नति अपि च समृद्ध्याः बहु सम्यक् सा ऊर्जादायिनी अपि च प्रेरणादायिनी अस्ति माता। बहु धन्यवादः। तर्हि अग्रे चलामः। अस्माभिः सह अजय गुप्ता अपि अत्र अस्ति। भवान् कृपया आगच्छतु, स्व अवबोधनम् अस्माभिः सह प्रेषयतु। सर्वेभ्यो नमो नमः। या देवी सर्वभूतेषु माता चंद्र घंटा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वयं वासन्ति नवरात्राय तृतीय दिने माता चंद्र घंटाय पूजिताम्। माता चंद्र घंटाय बीज मंत्रम ऐं श्रीं शक्तये नमः अस्ति। माता दुर्गाय तृतीय स्वरूपम माता चंद्र घंटाय अस्ति। माता चंद्र घंटा एस स्वरूपम अलौकिकता एवं दिव्यता दर्शयति। माता यस्य स्वरूपम बहु आकर्षणीय कल्याणप्रदम एवं शांतिप्रदम अस्ति। माता मस्तके घंटा आकाराय अर्धचंद्रम अस्ति, तर्हि माता नाम चंद्र घंटा अस्ति। माता स्वर्ण वर्णा अस्ति। माता 10 भुजा अस्ति। माता 10 भुजाए विभिन्न धरणे अस्त्र शस्त्र धारयति। माता वाहने सिंह अस्ति। माता मस्तके अवस्थित घंटे भयावह ध्वनि दुष्ट जने राक्षसे असुरे भयम उत्पन्न करोति। यदि माता घंटा चंद्र घंटा विधिवत पूजियत तर्हि वयम यशम एवं सम्मानम अर्जिताम। माता पूजा कष्ट निवारकः एवं हृदय रोग निवारकः अस्ति। ओम ऐं ह्रीं क्लीं चंद्र घंटाय नमः इति उक्तवान् अहं मम वक्तव्य शेष करिष्यामि। धन्यवादः। बहु उत्तमम् अजयजी, बहु सम्यक् प्रयासमस्ति। बहु सम्यक् रूपेण भवान् अद्य स्वबोधनम् अत्र अस्माभिः सह प्रेषितवान्। बहु धन्यवादः, बहु धन्यवादः। सम्यक् रूपेण भवान् पुनः यः अपि तत्र वर्तते कथा अपि च यः अपि स्वरूपः अस्ति तस्मिन् विषये अस्माकम् उद्बोधनं कारितवान्। बहु धन्यवादः। अपि च अहं न जानामि, परन्तु यदि सम्पूर्णविश्वे पश्यामः तो कीदृशी वार्ता भवति यत् यः अपि अस्माकं संस्कृत्याम् अस्ति तो यावत् कोऽपि पाश्चात्यजनः तस्य उपरि किञ्चित् रिसर्च् कृत्वा किञ्चित् न वदति तावत् जनाः सम्पूर्णविश्वे न स्वीकरिष्यन्ति। यदा भवान् उक्तवान् कि मातुः पूजा यः करोति तो तस्य कृते सा हृदयरोगाः ये भवन्ति तो समापनं भवन्ति। तो अहं चिन्तयामि अत्रापि कोऽपि वैज्ञानिकपक्षः भवितुं शक्यते। यतोहि ये अस्माकं ऋषयः मुनयः आसन् ते सम्यक् रूपेण ये दृष्टारः आसन् ते सर्वम् अवलोकनं कृतवन्तः। तो ते जनाः एव ये सामान्यजनाः सन्ति तेषां कृते विधि अपि च पूजापाठ अपि च यः अपि भिन्नविधिः सन्ति तस्य आयोजनां कृतवन्तः। सो अहं चिन्तयामि कि एतत् सर्वं करणीयं स्वजीवने अपि। पूजाम् अर्चनाम् अपि च यः अपि विधिः भवति जापं तो एतत् सर्वमस्ति। अपि च चित्रे अपि यदि वयं पश्यामः तो माता एव धारयति, जपमाला धारयति, अनेक वस्तूनि धारयति सा। तो एतत् सर्वं किञ्चित् सन्देशं दास्यति कि कथम् अस्माकं जीवने वयं पालनं कर्तुं शक्नुमः तस्य। अपि च एकः प्रश्नः अपि अस्ति, कृपया यः अपि जानाति कृपया मम प्रश्नस्य
निराकरणं करोतु। यत् चन्द्रघण्टा इति नाम कथं सा प्राप्तवती न जानामि कि भवान् उक्तवान् कि मस्तिष्के अर्धचन्द्रः अस्ति घण्टा इव, तो कोऽपि तिलकः अस्ति वा किञ्चित् इतोपि विशेषवार्ता अस्ति? अहम् एतस्यां न जानामि महोदय। आमाम्, अग्रे अपि भविष्यति। अस्तु। सङ्गीता महोदय, भवती वक्तुमिच्छति वा? हेण्ड् रेस् इति अस्ति। अस्तु अस्तु, तर्हि अग्रे अग्रे अपि चलामः। अस्माभिः सह आदर्श महोदय अत्र विराजमानः अस्ति। कृपया भवान् आगच्छतु, स्व अवबोधनं कृपया साझां करोतु। धन्यवादः सञ्चालकेभ्यः। भवान् सम्यक् कार्यं कारयति अद्य। भवन्तं प्रति अपि शुभकामनाः दत्त्वा सर्वप्रथमं तु अहं बालासुब्रह्मण्यं महोदयं श्रुतवान्, सङ्गीता महोदयां श्रुतवान्, अजय महोदयं श्रुतवान्। धन्यः जातः अहं। कियत् सुन्दर व्याख्यानं ते दत्तवन्तः। और बालासुब्रह्मण्यं महाभागात् उक्तवन्तः कि मयि सम्भाषणे दोषाः चिन्वन्तु। न वयं समर्थाः न स्मः। भवान् विद्वांसः अस्ति संस्कृत सम्भाषणे भो, किमर्थं वयं दोषाणां अहं विद्वान् अस्मि, अहं केवलं शिष्यः। निश्चयेन उदारता विद्या ददाति विनयं साक्षात् दर्शनं भवति भवितुं शक्यते अत्र अस्यां संलापशालायां। तो एषा उदारता अपि विद्यातः एव आगच्छति इति मन्ये अहम्। अस्तु, मम अपि आह्वानं जातः शीघ्रमेव। ये अपि जनाः संलापशालायां पृष्ठे आगच्छन्ति तर्हि अहं चिन्तयामि तेषां कृते तु किञ्चित् भेदभावः भवति, यतोहि ये जनाः अग्रे आगच्छन्ति ते सर्वं कथयन्ति। अतः ये जनाः पृष्ठे आगच्छन्ति तेषां कृते किञ्चित् चिन्तनीयं कि पुनरावृत्तिः न भवेत्, किं वदनीयं, कथं वदनीयं। तो निश्चयेन अहं किञ्चित् वक्तुम् इच्छामि। या देवी सर्वभूतेषु चन्द्रघण्टारूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। अस्माकं चैत्रनवरात्रस्य तृतीयदिवसे सर्वप्रथमं तु भवतां सर्वेषां कृते मम शुभकामनाः सन्ति। मित्राणि, अद्य वयं मातुः तृतीयरूपस्य चर्चाम् अत्र करिष्यामः च कुर्मः अपि अधुना वयं। यथा सर्वे उक्तवन्तः कि मातुः स्वरूपं कीदृशम् अस्ति। अहं चिन्तयामि वयं शैलपुत्री मातुः विषये वार्तां कृतवन्तः, ब्रह्मचारिणी मातुः विषये वार्तां कृतवन्तः। तत्र वयम् इदं ज्ञातुं शक्नुमः कि ब्रह्मचारिणी माता अविवाहिता अस्ति, अधुना विवाहः न जातः, अधुना तपम् आचरितवती। शैलपुत्री मातुः सह अपि एषा एव कथा आसीत्। किन्तु या चन्द्रघण्टा माता अस्ति तस्याः स्वरूपम् एतत् अवबोधयितुं शक्यते वा वयं ज्ञातुं शक्नुमः। चन्द्रघण्टा मातुः रूपं वयं ह्यः अपि वयम् उक्तवन्तः कि नवदुर्गा रूपम् अस्ति। दुर्गा भिन्न भिन्न न सन्ति, दुर्गा तु एका एव अस्ति, साक्षात् माता दुर्गा। किन्तु तस्याः भिन्न भिन्न समयेषु भिन्न भिन्न कालखण्डेषु यत् रूपं वर्णितम् आसीत् तस्य रूपः नवरूपम् इति विद्यन्ते अस्माकं समक्षे। अतः चन्द्रघण्टा रूपः मातुः विवाहितः रूपः अस्ति इति वयं ज्ञातुं शक्नुमः। यथा अमित जी प्रारंभे उक्तवान् यथा समाजे न्यायस्य स्थापनार्थं, समाजे अनुशासनस्य स्थापनार्थं, समाजे दानवानां विनष्टं करणार्थं च तारणं कृतवन्तः देवानां कृते। अतः माता उद्भूतवती। मित्राणि, अहं यथा सुब्रह्मण्यं महोदय बहु सम्यक् उक्तवान् कि मातुः वाम यत् पञ्चहस्ताः सन्ति तेषु हस्तेषु त्रिशूलः, गदा, तलवार, कमण्डलः इत्यादयः सन्ति। तत्पश्चात् यः दक्षिणानि हस्तानि सन्ति तेषु हस्तेषु कमलपुष्पः, तीरः, धनुषः, जपमाला, एका हस्ता वरमुद्रा रूपे अपि अस्ति, यथा वरदायिनी इति वक्तुं शक्यते। अर्थात् यदि अहं सम्पूर्णरूपेण मातुः स्वरूपं पश्यामि तर्हि मनसि एतत् कोलाहलं भवति कि भवन्तु पश्यन्तु भो, एकस्मिन् हस्ते मातुः हस्ते माला, जपमाला अपि अस्ति और एकस्मिन् समये मातुः हस्ते खड्गमपि अस्ति। तो एषा तु अस्माकं भारतीय परम्परा एव अस्ति यत्र शस्त्रं शास्त्रं द्वयोः गमनं भवति। अस्माकं पार्श्वे शस्त्रं विना शास्त्रं नास्ति और शास्त्रं विना शस्त्रमपि नास्ति। तो द्वयोः सङ्गममपि मातुः चित्रे वयं द्रष्टुं शक्नुमः।
मित्राणि वयं सर्वे जानीमः कि ये अपि स्त्रियः सन्ति, ये अपि मातुः स्वरूपाः सन्ति, तेषां शक्तिशालिन्यः सन्ति। ये अपि अस्माकं गृहेषु मातरः सन्ति, भगिन्यः सन्ति, पुत्रयः सन्ति, ते स्वरक्षणे समर्थाः न सन्ति। ते चिन्तयन्ति अधुना तु आधुनिकयुगे सर्वाः महिलाः स्वाधिकाराणां कृते गुञ्जमानं सन्ति, स्ववाणीम् उच्चे कुर्वन्ति। तथापि वयं पश्यामः अधुना अपि ग्रामेषु वा रूरल एरिया मध्ये वयं द्रष्टुं शक्नुमः कि ये अपि महिलाः सन्ति ते सर्वदा एव कष्टं सहनं कृत्वा पतेः प्रकोपं सहनं कृत्वा निवासं कृतवती। यतोहि ते न जानन्ति कि अस्माकं शक्तिं किमस्ति। नारी मध्ये सृजनस्य शक्तिः अस्ति। नारी लालनं करोति, तालनं करोति, पालनं करोति, पोषणं करोति। तो नारी कदापि शक्तिहीना दुर्बला अयि भो यया नार्यया एका नूतन जीवनस्य प्रादुर्भावं भवति। किं नारी अबला अस्ति, किं नारी दुर्बला अस्ति, किं नारी अशक्ता अस्ति? न भो, एषः सामर्थ्यः भगवान् ब्रह्मः पुरुषस्य कृते न दत्तवान्। नूतन जीवनस्य प्रारम्भं तु मातुः एव भवति। अतः अहं चिन्तयामि ते शक्तिस्वरूपा अस्ति, शक्तिसङ्ग्रहः अस्ति, ऊर्जायाः केन्द्रः अस्माकं समाजे वर्णिताः सन्ति। तथापि यदि वयं पश्यामः कि माता चन्द्रघण्टा रूपस्य कथा यथा उक्तवन्तः कि देवासुर संग्राम मध्ये मातुः प्रादुर्भावः जातः, यदि वयं पश्यामः कि अस्माकं समाजे अधुना असुराः सन्ति वा अधुना देवाः सन्ति वा? आधुनिक समये के असुराः, के देवाः च के माता चन्द्रघण्टा इति प्रश्नं भवेत्। इति प्रश्नं बहु प्रासङ्गिकम् अस्ति। यथा वयं वदामः कि पुराणेषु कथा आगच्छति, माता चन्द्रघण्टा आसीत्, असुराः आसन्, देवाः आसन्। किन्तु यदि वयम् आधुनिक प्रासङ्गिकता मॉडर्न रेलेवेन्स् विषये वार्तां करिष्यामः तर्हि अहं किञ्चित् अत्र अपि स्थापितुं कर्तुम् इच्छामि। राग, द्वेष, मोह, मद, मात्सर्य, तृष्णा, घृणा, क्रोध, अहंकार इति सर्वे असुराः सन्ति। एते सर्वे अस्माकम् असुराः सन्ति। स्नेह, वात्सल्य, निर्मल भावः, शान्ति, तपः, विद्या, वैभव, ऐश्वर्य अपि किमर्थं धर्मयुक्त ऐश्वर्यः, एते सर्वे देवाः सन्ति। और मातु किमस्ति? मातु अस्माकम् अस्माकम् आत्मा अस्ति। अर्थात आत्मनार्थं दृष्ट्वा एव कार्यं करणीयम्। भवान् यदि क्रोधं करोति न, भवान् सम्यक् जानाति कि क्रोधं मां दहति, क्रोध मुझे जलाएगा, तथापि क्रोधं करोति। आत्मा कथयति सर्वदा एव क्रोधं न करणीयं, क्रोधे न गमनीयं, तृष्णा न करणीयं, मोहमात्सर्य न करणीयं, तथापि वयं मोहमात्सर्यं करिष्यामः। अर्थात् अस्माकं दृढशक्ति, अस्माकं जिज्ञासा, अस्माकं प्रबला शक्ति अधुना इतोपि प्रबला नास्ति, वयं शोके गन्तुं शक्नुमः। अतः अहं कथयितुम् इच्छामि कि ये अपि आधुनिक असुराः सन्ति अस्माकं समाजे, तेषां विनाशनार्थं, तेषां मूलातः स्थापनार्थं मातुः वन्दना निश्चयेन करणीया। और ये अपि अस्माकं देशे अधुना तु संलापशाला यूट्यूब मध्ये अपि गच्छति। अहं चिन्तयामि ये अपि भारतवासिनः एतत् चलच्चित्रस्य श्रवणं करिष्यन्ति त सर्वान् मातुः प्रति मम निवेदनमस्ति, भवती शक्तिहीना नास्ति भो। अधुना अस्माकं देशस्य प्रथमा नागरिकी अपि एका महिला एव अस्ति, भारतस्य राष्ट्रपति एका महिला अस्ति। तो नारीषु बहु सामर्थ्यमस्ति। किन्तु यथा हनुमतः कथा आगच्छति, हनुमतः पार्श्वे सर्वम् आसीत्, तथापि हनुमान् विस्मृतवान् कि मम शक्ति किमस्ति, मम धैर्यं किमस्ति, मम विद्वता किमस्ति। तर्हि एकः जाम्बवन्तः आसीत्। जाम्बवन्तः अवबोधनं कारितवान् कि भवतः शक्ति सामर्थ्यं किमस्ति। अतः एव नवरात्रि पर्वः अस्माकं वर्षे, अस्माकं देशे, यथा बालसुब्रह्मण्यं महोदय उक्तवान् कि 2 वारम् आगच्छति अस्माकं वर्षे। अतः अहं चिन्तयामि नवरात्रि पर्वः अस्माकं कृते जाम्बवन्तः अस्ति। यथा जाम्बवन्तः हनुमतः प्रति आचरितवान्, हनुमतः शक्तिं स्मारितं कृतवान्, तथैव नवरात्रि पर्वः अस्माकं देशस्य महिलानां कृते, सम्पूर्ण विश्वस्य महिलानां कृते जागरणं कारयति कि भवती शक्तिशालिनी अस्ति और भवत्याः पूजा अस्माकं गृहे भवति, अस्माकं समाजे भवति च। वयं मातृ उपासनः, वयं भारतवासिनः स्मः, वयं मातृपूजनं कुर्मः, वयं मातुः उपासनां कुर्मः। तो इति मम किञ्चित् मतम् आसीत्। यतोहि पुनरावृत्तिः तु न करणीयम्।
तो इति एव अस्ति मित्राणि। अधुना तु अस्माकं व्रतम् अस्माकं गृहेषु वयं सर्वे जानीमः, वयं व्रतमपि आचरितवन्तः। वयं नवदिवस कोऽपि व्रतं करोति, कोऽपि अन्तिमे दिवसे व्रतं करोति। तो अहं चिन्तयामि नवरात्र्यस्य प्रयोजनं द्वयम् अस्ति। एका तु अस्माकं शारीरिक क्षमता अपि वर्धमाना भवति, तथैव अस्माकम् आध्यात्मिक चेतना अपि। अस्माकम् यतोहि 9 दिवसं पर्यन्तं मातुः स्मरणं, 9 दिवसं पर्यन्तं प्रातःकाले 6 वादने उत्थाय पूजा करणीयम्, अर्थात् अस्माकं दैनिक दिनचर्या अपि सम्यक् भवति नवरात्रिकारणात्। ये अपि जनाः कोऽपि जनः अस्ति ये पलाण्डु खादन्ति, प्याज लहसन् खादन्ति, ते यतोहि प्याज लहसुन तृष्णादायकः सन्ति, तामसिक पदार्थानि सन्ति। गीता मध्ये अपि श्लोकः आगच्छति। तो तामसिक पदार्थानां प्रयोगं गृहेषु न भवति, अर्थात् सम्पूर्ण गृहेषु, सम्पूर्ण वातावरणेषु एका सात्विक वातावरणस्य अपि निर्माणं भवति एव। अतः एषः नवरात्रः भवतां सर्वेषां कृते शुभं भूयात् इति उक्त्वा विरमामि। सादर धन्यवादः, नमस्कारः। अति उत्तमम्। भवतः उद्बोधनस्य पश्चात् अहं तु किञ्चिदपि वक्तुं न शक्नोमि। भवान् बहु सम्यक् रूपेण मातुः विषयं स्वीकृत्य यः अपि आधुनिकसमाजे तस्य नवरात्रौ प्रासङ्गिकता यः अपि अस्ति तस्मिन् विषये अस्माकं सम्यक् रूपेण बोधनं कारितवान् भवान्। पुनः धन्यवादः। अग्रे चलामः। आं सङ्गीता भवती। केवलम् एकं नवरात्र अस्माकं जामुवन्त् अस्ति इति नूतन भाव अस्ति। अहं नवरात्रि समये कोऽपि पूजाम् अथवा व्रतं न करोमि, परन्तु जामवन्त सादृश जागृति भवति इति मम माय टेक अवे को क्या बोलूं, दिस इज माय टेक अवे फ्रॉम योर दिस थिंग। अहम गृह्णामि जी। त्वं भवतः उद्बोधनस्य अहम गृहीतवती। बहुत धन्यवाद। आमखिला महोदया। या महोदय, बहु सम्यक् अस्ति, बहु सम्यक्। बहु तृप्तोऽस्मि तेभ्यः भाषणं श्रुत्वा। बहु तृप्तोऽस्मि। धन्यवादः। वयमपि धन्याः स्मः। बहु धन्यवादः आदर्शी। पुनः अग्रे चलामः। तर्हि अस्माभिः सह किरण् महोदय अपि अस्ति अत्र। भवान् कृपया आगच्छतु, स्वबोधनम् अस्माभिः सह प्रेषयतु कृपया। सर्वेभ्यो नमो नमः। अद्य शीर्षक चन्द्रघण्टा माता उपरि अस्ति। चन्द्रघण्टा देवी नवदुर्गा देवीषु एका प्रमुखा रूपा अस्ति। सा देवी त्रिशूलं तथा अनेक अस्त्रं धारयति। चन्द्रघण्टा देवी यजमानानां तथा भक्तानां प्रार्थनायां श्रवणे साधकानां च आशीर्वादं तथा कृपां करोति। तेषां शक्ति प्रार्थना अभिकुशला सदा अस्ति। एक
माता चंद्रघंटा विभिन्न नामानि ज्ञेयते। वृषभारूढा अपि माता चंद्रघंटायाः नाम अस्ति। चंद्रघंटा देवी अन्येषु देवतासु प्रार्थिता भवति। तेषां प्रार्थनायां देवी उन्नतिमार्गं प्रददाति, तथा धर्म अर्थ काम मोक्ष फलं प्रदायति। चंद्रघंटा देवी संसार क्लेश निवारणं करोति, धर्म मार्ग प्रदायति। तेषां पूजानां लोकानां सुखं शान्ति च प्राप्नोति इति अहं जानामि। माता विभिन्न रूपेण वर्तते। माता अहं जानामि एकं श्लोकं। विगतकाले how to say when I was child, यदा अहं शिशुः आसम् यदा अहं शिशु आसं तदा अहम् एकः श्लोक पठितवान्। अस्मिन् जीवने सप्त माताः सन्ति। आदौ माता गुरुपत्नी ब्रह्मणी राजपत्निका धेनु धात्री तथा पृथ्वी सप्तैत मातर स्मृता। एकं श्लोक अस्ति। किन्तु ये सप्त माताः देहस्य माता अस्ति, किन्तु माता दुर्गा भवानी सह आत्ममाता अस्ति। त आत्मा माता पूजित्वा वयं सर्वे तृप्ताः भवति। तर्हि माता देवी दुर्गाः सदैव पूजनीयम् इति मन्ये। धन्यवादः महोदय। बहु बहु सम्यक् किरण् महोदय, बहु सम्यक् अस्माकं भवान् स्वविचारान् संस्कृते प्रेषितवान् अस्माभिः सह। अहमपि एतत् पठितवान् यत् भवान् उक्तवान् सम्यक् रूपेण मातुः विषये ये सप्तमाताः वर्तन्ते। तर्हि अहम् एतदपि अत्र किञ्चित् योजितुम् इच्छामि यत् यदि पूर्वे वयं दृष्टवन्तः यथा माता शैलपुत्री मूलाधारचक्रेण सम्बन्धिता अस्ति, अपि च माता ब्रह्मचारिणी स्वाधिष्ठानचक्रे सम्बन्धिता अस्ति, तर्हि माता चन्द्रघण्टा अस्ति चक्रेण सम्बन्धिता अस्ति। तर्हि मणिपुरचक्रः यदि वयं पश्यामः तर्हि सूर्यतः सम्बन्धितः अस्ति। यदि वयं पश्यामः कि नाभ्याम् एव उपस्थितः अस्ति एषः चक्रः, और नाभि एतस्मिन् स्थाने ये वयं जानीमः यत् 72,000 नाडी अस्माकं शरीरे विद्यमानाः सन्ति, तो ते सर्वे अत्र आगत्य योजयन्ति, अत्र एव स्थानमस्ति। अपि च यदि वयं पश्यामः कि सूर्यात् सम्बन्धितः अस्ति, तर्हि सूर्यः यः अपि पृथ्व्याम् ऊर्जा अस्ति तस्य स्रोतः सूर्यः एव अस्ति। यः अपि अत्र जीवन अस्ति तत् सर्वं सूर्यात् एव अस्ति। यदि सूर्यः न भवति चेत् अत्र जीवनस्य प्रादुर्भावमपि भवितुं न शक्नोति। तर्हि माता चन्द्रघण्टा अपि अधुना सम्बन्धिता अस्ति। यदि वयं पश्यामः मणिपुरचक्रात्, तर्हि यदि अत्र वयं किञ्चित् ध्यायामः तर्हि अस्माकं जीवने अपि ऊर्जायाः स्रोतः वयं भवितुं शक्नुमः। सूर्य एव
प्रकाशं कर्तुं शक्नुमः और ये अन्यजनाः सन्ति तेषां जीवने अपि किञ्चित् सृजन कर्तुं शक्नुमः। और यदा आदर्शमहोदयः उक्तवान् यत् माता एव अस्ति यः सृजनात्मकतायाः स्रोतः अस्ति अपि च सक्षमा एव अस्ति, तर्हि एतत् किञ्चित् गुणं स्वजीवने अपि धारण कर्तुं वयं शक्नुमः। तो बहु धन्यवादः किरण् महोदय, भवान् सम्यक् उक्तवान्। तर्हि अग्रे चलामः। अस्माभिः सह उज्ज्वल पाण्डे जी अपि अत्र अस्ति। भवान् कृपया आगच्छतु, किञ्चित् वदतु अस्माभिः सह। उज्ज्वल जी। भवान् न वदिष्यति वा? नमो नमः सर्वे। नमो नमः। अभी मुझे संस्कृत इतना बोलना आता नहीं, इसलिए मैं अस्माकं प्रकल्पम् एतदेव अस्ति यत् किञ्चित् संस्कृते वदामः। किञ्चित् दोषः अपि भवितुं शक्यते, कापि वार्ता नास्ति, किञ्चित् प्रयासं करोतु। मम नाम उज्ज्वला अस्ति and and मम प्रयासं कुरुता, परन्तु इति सफलं न अस्ति। परन्तु प्रत्येकदिवसे अहं यत् सङ्कल्पशालाया आगच्छामि, अहं सीखनं प्रयासं कुर्ता प्रत्येकदिवसे। सम्यक् भवतः प्रयासं सफलमेव अस्ति। भवान् सम्यक् प्रयासं करोति। इतोपि यदि मातुः विषये किञ्चित् वक्तुमिच्छति कृपया वदतु। भारतवर्षे अहं द्वे नवरात्रे पूज्यति। प्रथमा गुप्तनवरात्रा इति गुप्तनवरात्रा अस्ति। द्वितीया नवरात्रा शीतकाले भवति इति नवरात्रा चैत्रमासे भवति इति कुमारजी वदनेन भय जना कुछ जना द्वैदिवसेन व्रतं करोति, कई जना 9 दिवसेन व्रतं करोति। अहं प्रथमदिवसेन व्रतं करोति च अष्टमी दिवसेन व्रतं करोति। अहम् इति अहं श्रुत्वानं प्रत्येक ये जो वक्तानां प्रत्येक वक्तानां च जानकारी भवत इति चंद्रघंटा माता है तृतीय दिवसे च अन्य मात्र रूपेण। धन्यवाद। बहु धन्यवादः। उत्तमं भवान् प्रयासं कृतवान्। अहं एकं प्रश्न। आम् संगीता महोदय। भवान् उक्तवान्
प्रत्येक देवी चक्र चक्र से निश्चित चक्र रिप्रेजेंट करती है, दर्शयती, और आई डोंट नो, हाँ, रिप्रेजेंट करती का मतलब दर्शयती। ओके, नवरूपाणि देव्याः नवरूपाणि सन्ति, परन्तु चक्राः केवलं सप्तचक्राः सन्ति। तो कृपया एक्सप्लेन करें, विवरणतु। मम योगशास्त्रे सम्यक् रूपेण प्रवेशनं तो न अभवत्, परन्तु यदा प्रत्येकस्मिन् दिवसे यः विषयः आगच्छति तर्हि मम अपि अन्वेषणं भवति तत्र, और किञ्चित् अपि यः ज्ञानमस्ति तो अहमपि एतत् जानामि। परन्तु चक्राः यदि पश्यामः तो अस्माकं शरीरे अहं चिन्तयामि 114 इति चक्राः वर्तन्ते, परन्तु मुख्यरूपेण सप्तचक्राः सन्ति, ये प्रमुखाः सन्ति अस्माकं शरीरे। तो चिन्तयामि कि ये माताः सन्ति न, नव मातारः सन्ति, तो तत्र भवितुं शक्यते यत् कोऽपि माताद्वयं वा कोऽपि एकेन चक्रेण सम्बन्धिता अस्ति। तो एवं यदि अग्रे अपि विषयः आगमिष्यति तो मम बोधनमपि तदा एव भविष्यति। अधुना तो मम पार्श्वे अपि एतस्य ज्ञानं नास्ति, तो धन्यवादः। अहं किञ्चित् वक्तुम् इच्छामि। अहं संगीता महोदयायाः जिज्ञासां दृष्ट्वा बहु आश्चर्यचकितोऽस्मि। अहं बहु धन्योऽस्मि यथा एतादृशं, यतोहि प्रश्नः एव व्यक्तीनां स्वधनम् अस्ति। यदा व्यक्तिः प्रश्नं करोति तर्हि तस्य एव विकासं भवितुं शक्यते। तो धन्याः संगीता महोदया, धन्यः तासां प्रश्नः अपि। इतोपि कोऽपि वक्तुमिच्छति वा? किञ्चिदपि अत्र योजयितुमिच्छति वा? कोऽपि प्रश्नः अस्ति चेत् पृच्छतु कृपया। अस्माकं कार्यं किमस्ति वा किञ्चिदपि, नो चेत् समापनं प्रति गमिष्यामः। आम् आदर्शि। यथा भगवद्गीता मध्ये एकः श्लोकः आगच्छति, यदा यदा हि धर्मस्य ग्लानिर्भवति भारतम् अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। तो सर्वे कथयन्ति कि कृष्णः अपि धर्म स्थापनार्थं हिंसा कृतवान्। अयि भो, किं कृष्ण हिंसा कृतवान् वा? एतत् प्रश्नः आगच्छति। जनाः कथयन्ति यथा कृष्णः छद्म सहायता स्वीकृतवान्, दुर्योधनेन सह छल कृतवान्, भिन्न भिन्न वार्ताः सन्ति। तो वयमपि कर्तुं शक्यते। तर्हि तेषां प्रति यः प्रश्नः भवति, किं भवान् कृष्णः अस्ति वा? किं भवान् धर्मक्षेत्रे अस्ति वा? भवन्तः पश्यन्तु, भवन्तः कृष्णेन सादृशः योग्यतां स्वीकर्तुम् इच्छन्ति, किन्तु किं भवत्सु तस्याः योग्यतायाः मूल्याः सन्ति वा? किं भवान् कृष्णसदृशः चक्रधारी अस्ति वा? कृष्णसदृशः जितेन्द्रियः अस्ति वा? कृष्णसदृशः त्रिकालदर्शी अस्ति वा? नास्ति। महोदय, संचालक महोदय, यथा माता अस्ति, मातुः हस्ते अपि शस्त्राणि विद्यन्ते। अतः वक्तुं शक्यन्ते, अरे हिन्दुधर्मे तु, हिन्दुपरम्परायां तु हिंसा भवति। तो श्लोकः अस्ति अस्माकं पार्श्वे, अहिंसा परमो धर्मः, धर्महिंसा तथैव च। श्रीरामः कथयति, रामायणे आगच्छति, सठे साठ्यं समाचरेत्। यदा रामः समुद्रस्य पार्श्वे गतवान्, बहु अनुनयं कृतवान्, बहु विनयं कृतवान्, मधुरतया गीतं गीतवान्, मधुरतया स्तोत्रं पठितवान्, हे समुद्रः मां प्रति मार्गं ददातु, अहं लङ्कापुरीं गन्तुम् इच्छामि। ततः अपि समुद्रः मौनः जातः। तथैव किं कृतवान्? धनुष मध्ये तीरं स्थापनं कृतवान्, बहिरागतवान्। अर्थात् दुष्टेन सह दुष्ट व्यवहारः एव भवितुं शक्यते।
यदा कोऽपि व्यक्ति दुष्ट अस्ति, कोऽपि व्यक्ति मिथ्याचारी अस्ति, कोऽपि व्यक्ति नास्तिकः अस्ति, कोऽपि व्यक्ति दुष्टः एव वक्तुं शक्यते, नकारात्मकः अस्ति, तर्हि तया सह अपि सकारात्मक कार्यं न करणीयम्। अस्माकं साङ्ख्यदर्शने अपि एका वार्ता आगच्छति कि एकः एकः गुरुः आसीत्, सः शिष्यं प्रति ज्ञानं दत्तवान् कि हे शिष्यः, विश्वस्य सम्पूर्णजीवजन्तुषु सम्पूर्णकणेषु ईश्वरः अस्ति। तो एकदा सः बालकः मार्गे गतवान् आसीत्, मार्गे किञ्चित् यज्ञसमिधाया कृते वने गतवान् आसीत्। तो यदा सः वनात् आश्रमं प्रति आगमनं भवति तस्य, तर्हि सः दृष्टवान् कि एकः गजः आगच्छति, और गजः अपि मदमस्त गजः अस्ति, और गजस्य उपरि तस्य नेता अपि अस्ति, यः गजस्य सञ्चालनं करोति। तो सः वारं कथयति, मार्गात् बहिर्गच्छतु, एषः गजः मूर्खः अस्ति, एषः गजः विनाशं करिष्यति। तो सः किं चिन्तयति, किं वदति एषः, अयि भो, नेत्रेषु अपि नेता मध्ये अपि ईश्वरः अस्ति, गज मध्ये अपि ईश्वरः अस्ति। और सः मार्गात् बहिः न गतवान्, अतः गजः तस्य दण्डं दत्तवान्। अर्थात तर्हि गुरुवर्यः शिष्यं प्रति उक्तवान् कि अरे मूर्खः, अहम् उक्तवान् कि गज मध्ये तु ईश्वरः अस्ति, किन्तु गजस्य उपरि यः व्यक्ति अस्ति तस्य वार्ता न श्रवणीया वा, तस्य अपि मतं स्वीकरणीयं न। अर्थात एतस्मात् उदाहरणात् अहम् एतदेव वक्तुम् इच्छामि कि वयं यदा अपि यः अपि अस्माकं कृते लाभप्रद वस्तूनि सन्ति, लाभप्रदानि वस्तूनि, छल कर्तुं शक्यते, कृष्णः छल करोति, दण्ड दातुं शक्यते, सः अपि दण्ड ददाति। पात्रता अस्ति वा? वयं चिन्तयामः कि अस्माकं गृहेषु सीता इव पत्नी भवेत्, अस्माकं गृहेषु राम इव पुत्रः भवेत्। भवान् दशरथ अस्ति वा? भवान् सीता अस्ति वा कि भवतः पति राम सदृशः भविष्यति? अर्थात् अपेक्षा आत्मनः प्रतिकूलानि परिसां न समाचरेत्। यस्य प्रकारस्य आचरणं वयं जनात् इच्छामः, तस्य प्रकारस्य आचरणम् अस्माकं संस्कारेषु, अस्माकं व्यवहारेषु, अस्माकं वृत्तेषु, अस्माकं मनसि अपि भवेत् इति वार्ता आगच्छति। अतः या माता अस्त्र शस्त्र धारणं करोति, अधुना अपि मित्राणि, अधुना तु सेना मध्ये पश्यन्तु, आर्मी मध्ये पूर्वस्मिन् काले महिलाः प्रतिबन्धिताः आसन्, किन्तु अधुना आर्मी मध्ये अपि अस्माकं महिलाः गच्छन्ति। नभसेना मध्ये, जलसेना मध्ये और वायुसेना मध्ये अपि अस्माकं महिलाः अस्माकं नेतृत्वं कुर्वन्ति। अस्माकं प्रथम पायलट् अपि अस्ति, यः अधुना पद्मश्री प्राप्तवती, नाम विस्मरामि, अहं दृष्ट्वा वक्तुं शक्यते। अर्थात् कस्मिंश्चिदपि क्षेत्रे एवरेस्ट मध्ये नारी एव अस्ति, सर्वेस्मिन् श्रेष्ठ भारतीय विभागेषु नारी अस्ति। अधुना अस्माकं विश्वविद्यालयस्य तु अस्माकं महाविद्यालयस्य प्राचार्या अपि एका नारी अस्ति, अमेरिका देशस्य उपराष्ट्रपति एका महिला अस्ति। अर्थात् महिलायाः पार्श्वे सर्वसमर्थ्यम् उपलब्धाः सन्ति, किन्तु या महिला एव सन्ति, ये स्वस्य कृते ध्वनि गुञ्जमानं करिष्यति, कोऽपि पुरुषः न आगमिष्यति भवत्याः कृते। अहं वक्तुम् इच्छामि सर्वाः महिलानां कृते, कोऽपि पुरुषः न आगत्य भवतः अधिकारस्य विषये वार्तां करिष्यति इति भवती एव अस्ति, यदि भवती एव अस्ति स्व अधिकारस्य विषये वार्तां करिष्यति। अतः स्वध्वनि स्वयमेव भवतु, कोऽपि अन्यः न भवतु, यतोहि भवती शक्तिस्वरूपा अस्ति। अतः शक्ति स्मरेत्। तो वो हिंसा वाली बात अहम चिंताएं बहु महत्वपूर्ण वार्ता अस्ति। अतः धर्मस्य स्थापनार्थम, सत्यम स्थापनार्थम, वृत्तम स्थापनार्थम, धैर्यम स्थापनार्थम और दानवानां दुष्टानां ये अपि अमनीषिणां जनानां सन्ति, तेषां विनाशस्य कृते निश्चयेन दण्डप्रावधानं भवेत् और तेषां विनाशं भवेत्। अतः सा हिंसा नास्ति, सा हिंसा एक प्रकारस्य अहिंसा एव अस्ति। किन्तु द्रष्टव्यं कः करोति, माता करोति, यतोहि तस्याः पार्श्वे पात्रता अस्ति। भवतः पार्श्वे पात्रता अस्ति वा, एतत् चिन्तनीया वार्ता। एकादशी अति उत्तमम्। स्वजीवने परिवर्तनं करणीयं सर्वप्रथमं। हिंसा मनसि should not be there. मनसि न भवेत् हिंसा। हिंसा करणीयं because it is necessary, but मनसि शांत रहना चाहिए।
भवान् देवन आसुर प्रवृत्ति उक्तवान्। एकं श्लोकः अस्ति गीताया, द्वौ पुरुषो लोके देव आसुर एव च। देव देव एंड आसुर, देव असुर दोनों हमारे में ही एग्जिस्ट कर, उभयोः अस्माकं प्रवृत्ति, द्वयोः अस्माकं प्रवृत्ति अस्ति, अस्ति न, अस्ति सन्ति स्तः। में सात्विक राजसी तामसी मनुष्यस्य पुरुषस्य प्रकृति अस्ति, सर्वे त्रिगुणाः सन्ति। सो तामसी बढ़ना नहीं चाहिए। धन्यवाद, बहुत अच्छा से आपने बताया। बहु सम्यक उक्तवान्, धन्यवाद। आम्, निश्चयेन निश्चयेन भवती बहु सम्यक् उक्तवती यत् अस्माकम् अन्तः एव द्वयोः विद्यमानाः स्तः। अपि च अहम् एतदपि चिन्तयामि कि यः अपि पक्षः वयम् अधिकं तत्र ध्यानं करिष्यामः, यदा अस्ति कि तत्र भोजनं प्रदानं करिष्यामः, तो सः पक्षः एव वृद्धं भवति। यदि असुरं प्रवृत्ति यः अस्ति, यदि तत्र वयं वृद्धिं करिष्यामः, तत्र पालनं करिष्यामः, तस्य पोषणं करिष्यामः, तर्हि अस्माकं मनसि अपि च अस्माकम् अन्ते तादृशी प्रवृत्तिः एव वृद्धिं भविष्यति। और यदि यः देवपक्षः अस्ति तत्र वयं ध्यानं करिष्यामः, तस्य पालनं पोषणं करिष्यामः, तो अस्माकम् अन्ते अपि तादृशीः विचारान् अपि च बहिः अपि, यतोहि सर्वं ऊर्जा एव अस्ति। यदि पश्यामः कि वाइब्रेशन्स्, तो अस्माकं शरीरात् यः अपि वाइब्रेशन्स् उद्भवन्ति, तो तत् अपि ये जनाः सन्ति अस्माभिः अस्माकं पार्श्वे, तो ते जनाः अपि किं प्रभावं ते जनाः अपि स्वीकर्तुं शक्नुवन्ति। तो बहु सम्यक् सर्वे स्व उद्बोधने बहु सम्यक् रूपेण ज्ञान अत्र वर्षा वृष्टि ज्ञानस्य वृष्टि भूतवती। तो बहु सम्यक् अद्य मनसि सन्तुष्टः जातः और चिन्तयामि कि अधुना मस्तिष्कः प्रफुल्लितः अस्ति कि अद्य तो बहु सम्यक् सामग्री आगतवती। आम् आदर्शि, क्षम्यताम्, अहम् अद्य अधिकं वदामि, किन्तु मम एक व्यक्तिगत अनुभवः अस्ति। मम पितामहः नवरात्रि पर्वं करोति, नवरात्रस्य उपवासमपि करोति, और यस्य प्रकारस्य कार्यं सः करोति, अहम् इच्छामि कि तस्य कार्यस्य विवरणम् अस्मिन् समूहे गन्तव्यं। मित्राणि, वयं सर्वे जानीमः भगवद्गीता मध्ये 18 अध्यायाः सन्ति, और नवरात्रि मध्ये 9 दिवसाः भवन्ति, कदाचित् 8 दिवसाः अपि भवितुं शक्यन्ते, यतोहि अस्माकं भारतीयगणनानुसारं भवति। तो मम पितामहः किं करोति, एकस्मिन् दिवसे 2 अध्यायानां पारायणं करोति। एकस्मिन् दिवसे, यथा प्रथमे दिवसे 2 अध्यायानां पारायणम्, अर्थात् 9 दिवसेषु सम्पूर्ण भगवद्गीतायाः पारायणं भवितुं शक्यते। वयं तस्य पार्श्वे भूत्वा भगवद्गीतां शृणुमः, यदा वयं ग्रामे निवसामः अस्माकं पितामहेन सह, तो बहु सम्यक् भवति स्म तस्मिन् काले कि सम्पूर्ण गीतायाः रिविजन् अपि भवितुं शक्यते, और सः तु सर्वे श्लोकाः कण्ठस्थाः सन्ति, यतोहि वारं वारं पठन्ति न, तो रटन विद्यातः सम्पूर्ण श्लोकाः कण्ठबद्धाः सन्ति। अतः अस्माकं गृहेषु भगवद्गीता निश्चयेन अस्ति एव, अतः तस्य पारायणं निश्चयेन करणीयं, तर्हि अस्माकं भवितुं शक्यते। सुषमा स्वराज महोदया बहु सम्यक् एकदा उक्तवती स्व उद्बोधने, यथा अस्माकं भगवद्गीता मध्ये कति श्लोकाः सन्ति, सप्तशतं श्लोकाः सन्ति, और अस्माकं वर्षेषु कति दिवसाः सन्ति, अस्माकं वर्षेषु 57+300 दिवसाः सन्ति, अर्थात 700 श्लोक हैं, और 300 मानते हैं, 300 दिन है, तो 300 गुना 200 600, अर्थात यदि वयम् एकस्मिन् दिवसे 2 श्लोकं पठामः, 3 श्लोकं पठामः, तर्हि एकस्मिन् वर्षे एव सम्पूर्ण भगवद्गीतायाः पाठनं भवितुं शक्यते।
अतः मित्राणि अस्माकं ये अपि भारतीयरत्नानि सन्ति, अस्माकं भारतीयरत्नानि सन्ति, ते सर्वे तानि सर्वाणि रत्नानि अस्माकं भगवद्गीतायाम्, अस्माकम् उपनिषत्सु, अस्माकं वेदेषु, अस्माकं पुराणेषु अस्ति। अतः देवानां स्तुतिः भवेत्, देवानां नैवेद्यं पुष्पार्पणं भवेत्, दीपज्वलनं भवेत्, किन्तु ये अपि अस्माकं ग्रन्थाः सन्ति, रामायणं, महाभारतं, भगवद्गीता, पुराणं, ब्रह्मसूत्रं, तस्य पाठनमपि भवेत्। यतोहि यदि वयं न तस्य पाठनं करिष्यामः तर्हि कः तस्य पाठनं करिष्यति। अतः पूजासु श्रेष्ठा पूजा पुस्तकाध्ययनम् अस्ति, धार्मिकपुस्तकानाम् अध्ययनम् अस्ति। धन्यवादः कुमार महोदय। इतोपि कोऽपि वक्तुमिच्छति? नो चेत् वयं समापनं प्रति गमिष्यामः। अस्तु, तर्हि शान्तिपाठं करिष्यामः। कोऽपि शान्तिपाठं कर्तुमिच्छति वा? कौन सा करना है? सहना भवतु सर्वे भवन्तु सुखिनः। उभौ अपि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्ति, मा कश्चित् दुःखभाग् भवेत्। ओम शांति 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 ही। दूसरा भी करना है, रहने दें, बहुत है ना। ओम कौन सा कारयतु भगिनी, कारयतु। कौन सा भूल गई मैं। सहना भवतु, कठोपनिषदात्। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहे तेजस्विनामधीतमस्तु मा विद्विषावहे। ओम शांति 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 ही। धन्यवाद। धन्यवादः। शुभरात्रिः। पुनर्मिलामः। पुनर्मिलामः। धन्यवादः आगमनस्य कृते। शुभरात्रिः। अवश्यमेव। नमो नमः। शुभरात्रि शुभरात्रि शुभरात्रिः। प्रणमामि। शुभरात्रि। शुभरात्रिः।